शुभं मंगलं कल्याणं जनयति इदमासनं स्वस्तिकासनम्। अधुना स्वस्तिकासनस्य अभ्यासं कुर्मः। प्रथमं दण्डासने सम्यक् उपविशन्तु, पादौ समौ प्रसारयन्तु, मेरुदण्डं ऋजु धारयन्तु। इदानीं वामजानं नमयित्वा वामपादं दक्षिणऊरोः अन्तर्भागे स्थापयन्तु। अनन्तरं दक्षिणजानं नमयित्वा दक्षिणपादं वामजङ्घायाः ऊरूणां च मध्ये स्थापयन्तु। उभौ हस्तौ जान्वोः उपरि निधाय चिन्मुद्रां धारयन्तु। ग्रीवा शिरः मेरुदण्डं च समरेखायां सन्तु। स्कन्धौ विश्रामयन्तु। नेत्रे निमील्य भ्रूमध्यां ध्यायन्तु। शनैः शनैः दीर्घं समञ्च श्वासोच्छ्वासं कुर्वन्तु। सावधानताः। जानुगुल्फकटिपीडायां वा बलात् आसनं मा कुरुत। आवश्यकता चेत् उपवेशनार्थं कम्बलं वा उपधानं प्रयुञ्जेत। लाभाः। एतदासनं ध्यानाय प्राणायामाय च श्रेष्ठं। मेरुदण्डं सम्यक् धारयति, कटिजङ्घागुल्फानां लाघवं वर्धयति, मनः प्रशान्तयति, एकाग्रतां वर्धयति तथा शारीरिकमानसिकस्थैर्यं जनयति।